नमो नमः। संस्कृत शिक्षा विभाग है राजस्थानं द्वारा आयोज्यमाने नूतनोपागममाध्यमेन शिक्षणस्य अस्यां कक्षायां सर्वेषां हार्दं स्वागतम्। अस्यां कक्षायां वयं वरिष्ठोपाध्यायकक्षायाः साहित्यशास्त्रस्य निर्धारितपाठ्यपुस्तकं काव्यशास्त्रालोकः इत्यस्य अन्तर्गते चन्द्रालोकः नामक ग्रन्थस्य षष्ठं मयूखं पठिष्यामः। तत्रापि च वृत्तिनिरूपणप्रसङ्गे वयं चर्चां करिष्यामः। काव्येषु वृत्तीनां किं महत्त्वं, का उपयोगिता, एतस्य कृते आचार्य जयदेवः प्रथमे मयूखे यदा काव्यलक्षणं लिखितवान् तदा एव उक्तवान्, निर्दोषा लक्षणवती सरीतिर्गुणभूषणा सालङ्काररसानेक वृत्तिर्वाक् काव्यनाम भाक्। अत्र वृत्तिर्वाक् काव्यनाम भाक् अनेन माध्यमेन आचार्य जयदेव वृत्तीनां काव्येषु महत्त्वं प्रतिपादितवान्। अर्थात् काव्येषु वृत्तीनां प्रमुखं स्थानं वर्तते। अतः अस्मिन् षष्ठे मयूखे आचार्य जयदेवः वृत्तिनिरूपणं करोति। वृत्तिभेदाः। आचार्य जयदेवः वृत्तीनां पञ्चभेदानां वर्णनं करोति। प्रथमा वृत्ति मधुरा, द्वितीया प्रौढा, तृतीया परुषा, चतुर्थी ललिता, पञ्चमवृत्ति च भद्रावृत्ति अस्ति। अग्रे वयम् एतासां वृत्तीनां सोदाहरणं पठनं करिष्यामः। सर्वप्रथमं मधुरावृत्तेः लक्षणं प्रतिपादयति। मधुरायां समाक्रान्ता वर्गस्थः पञ्चमैर्निजैः लकारश्च लसंयुक्तो ह्रस्वव्यवहितौ रणौ। अर्थात् मधुरायां वृत्त्यां वर्गस्थाः ये कूचु टू पो एते वर्गाः, तेषु वर्गेषु स्थितः वर्णः निजै पञ्चमै वर्णै यदि समाक्रान्ता भवन्ति, संयुक्ताः भवन्ति, तदा मधुरावृत्ति भवति। अग्रे च आचार्य जयदेव लिखति, लकारस्य लसंयुक्तो, लकारस्य संयोग लकारेण सह अपि अस्यां वृत्त्यां भवति। ह्रस्व व्यवहितौ रणौ, अर्थात् ऋकार णकारस्य ह्रस्वस्वरेण युक्तः भवति। अग्रे उदाहरणं पश्यामः। अंगभंगो लसल्लीला तरुणी स्मरतोरणम्। अस्मिन् उदाहरणे यथा अंग अत्र गकारः गकारेण सह संयुक्तः, भंग इत्यत्रापि गकारः गकारेण सह संयुक्तः। अग्रे च भंगो लसल्लीला, अत्र लकारस्य लकारेण सह संयोगकारणेन अत्र मधुरावृत्ति। अग्रे च रकारस्य ह्रस्वस्वरेण युक्तः प्रयोगः अभवत्। अतः अस्मिन् उदाहरणे मधुरावृत्ति अस्ति। द्वितीयम् उदाहरणं, लता कुञ्जं गुञ्जन् मधवदलिपुञ्जं च पलयन्। अत्रापि कुञ्जम् अत्र जकारस्य संयोगः इयकारेण सह, गुञ्जन जकारस्य संयोगः इयकारेण सह, पुञ्जम् अत्रापि च जकारस्य यकारेण सह संयोगात् अत्रापि मधुरावृत्ति एव वर्तते।
अग्रे द्वितीया वृत्ति अस्ति प्रौढ़ा। प्रौढ़ावृत्तेः लक्षणं रेफाक्रान्तावर्गयणाष्टवर्गात् पञ्चमाधृते कपाक्रान्तस्थवर्गः स्यात् प्रौढ़ायां चकमूर्धता। प्रौढ़ावृत्त्यां टवर्गात् पञ्चमाधृते अर्थात टवर्गस्य वर्णान् परित्यज्य पंचम वर्णांच सर्वेषाम् एव वर्गाणां पंचम वर्णं परित्यज्य वर्गीययणाः रेफाक्रान्ता। वर्गेषु ये अवशिष्टाः वर्णाः सन्ति ते यकारः णकारः रेफाः क्रान्ताः भवन्ति अर्थात रकारेण सह संयुक्ताः भवन्ति। तवर्गः कपाक्रान्तः अर्थात तवर्गस्य संयोगः कवर्णेन सह पवर्णेन सह च भवति। अन्यच्च कमूर्धता ककारस्य प्रयोगः मूर्धनि भवति अर्थात अनन्तरं भवति। उदाहरणं पश्यामः। तर्कचातुर्यपूर्णोक्ति प्राप्तोत्कटधियां वृथा। उदाहरणेऽस्मिन् तर्कचातुर्य इत्यत्र रकारस्य ककारेण सह यकारेण सह च संयोगः अस्ति। उक्ति प्राप्त च इत्यत्र तवर्णः ककारेण पकारेण सह च प्रयुक्तः। उत्कटे इत्यत्र ककारस्य प्रयोगः मूर्धनि अभवत् अतः अत्र प्रौढ़ावृत्ति ज्ञातव्या। अग्रिमा वृत्ति अस्ति परुषा। परुषावृत्तेः लक्षणं सर्वैरूर्ध्वैः सकारस्य सर्वैरेफस्य सर्वथा रहोर्द्वे धातु संयोगः परुषायां सशौ स्वतः। परुषायां वृत्त्यां सकारस्य संयोगः ऊर्ध्वः भवति। सर्वैः वर्णैः सह च भवति। रेफस्य संयोगः सर्वैः वर्णैः सह सर्वथा अर्थात ऊपरी अधः च रेफस्य संयोगः सर्वैः वर्णैः सह भवति। रहोतु द्वेधा अर्थात रकारस्य हकारस्य तु संयोगः ऊपरी अधोभावेन एवं द्विधा प्रकारेण संयोगः भवति। शशौ स्वतः अर्थात तालव्य शकारस्य मूर्धन्य शकारस्य च प्रयोगः स्वतंत्र रूपेण भवति। यथा उदाहरणं लिखितं वीप्सोत्सर्पन्मुखाग्राद्रं बर्हिजर्हे कृशस्त्रिशम्। अस्मिन् उदाहरणे वीप्सोत्सर्पन् अत्र सकारस्य पूर्वं पकारः संयुक्तः सकारस्य अनन्तरं च तकारस्य संयोगः अस्ति। अग्रे च मुखाग्राद्रम् अत्र ग्रा इत्यत्र रकारस्य प्रयोगः अधोभागे अभवत्। अग्रे च ग्राद्रम् अत्र द्रम् इत्यत्र रकारस्य प्रयोगः ऊर्ध्वम् अधोभावेन च कृतवान्। जहर्रे इत्यत्रापि रकारस्य अधोभावेन प्रयोगः अभवत्। अग्रे च कृशस्त्रिशम् इत्यत्र तालव्यशकारस्य मूर्धन्यशकारस्य च प्रयोगः स्वतन्त्ररूपेण अभवत्। अतो अत्र परुषावृत्तिः अस्ति। चतुर्था वृत्तिरस्ति ललिता। एतस्य लक्षणं लकारोऽन्यैर्संयुक्तो
लघवो घभधाम रसवो। ललितायां वृत्त्यां लकारः अन्यैः वर्णैः सह असंयुक्तः भवति, अर्थात स्वतंत्र रूपेण लकारस्य प्रयोगः भवति। घ भ ध र स एतेषां वर्णानां लघु रूपेण प्रयोगः भवति। एतादृशं लक्षणं यत्र भवति तत्र ललितावृत्ति मन्यते। ललितावृत्तेः उदाहरणं ललनारभसं धत्ते घनाटोपे महीयसी। अत्र ललना इत्यत्र लकारस्य प्रयोगः स्वतन्त्ररूपेण असंयुक्तरूपेण अभवत्। धकारस्य भकारस्य रकारस्य च सकारस्य च प्रयोगः अपि स्वतन्त्ररूपेण अभवत्, अतो अत्र ललितावृत्ति अस्ति। अन्तिमा वृत्तिः अस्ति भद्रा। भद्रावृत्त्याः विशिष्टं लक्षणमत्र नास्ति, तथा शेषा भद्रायाम् इति वृत्तयः। एवमेव ये अवशिष्टा वर्णाः सन्ति तेषां यदि प्रयोगः कुत्रचित् भवति तत्र भद्रावृत्ति जायते। उदाहरणं यथा घनाटोपे महीयसी। अत्र सर्वे वर्णाः असंयुक्ताः, अतः भद्रावृत्तिरस्ति। धन्यवादः। पुनर्मिलामः।